మీరు అనుకోని విధముగా పలు ఆశ్చర్యములు మీ జీవితంలో జరగడానికి ఒక్కసారి వినండి లక్ష్మీ నరసింహ స్తోత్రము. ఈ స్తోత్రము విన్న కొన్ని ఘడియలోనే మంచి వార్తను వింటారు. ఓం శ్రీమత్పయోనిధి నికేతన చక్రపాణే భోగీంద్ర భోగమణిరాజిత పుణ్యమూర్తే యోగీశ శాశ్వత శరణ్య భవాప్తిబోధ లక్ష్మీ నృసింహ మమ దేహి కరావలంబం బ్రహ్మేంద్ర రుద్రమరుతర్క కిరీటకోటి సంఘట్టితాంఘ్రికమలామలకాంతికాంత లక్ష్మీలసత్కుచ సరోరుహరాజహంస లక్ష్మీ నృసింహ మమ దేహి కరావలంబం సంసారధావగహనాకర భీకరోరు జ్వాలావలీపిరతితక్తతనూరుహస్య त्वत्पादपद्मसरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बं संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थपटिशाग्रजशोभमस्य प्रोक्तं पितप्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बं संसारकूपमधिघोरमघातमूलम् सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देवकृपया पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बं संसारभीकरकरीन्द्रकराभिघात निष्पीड्यमानवपुषः सकलार्थिनाश प्राणप्रयाणभवभीतिसमाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बं संसारसर्पविषतिक्तमहोग्रतीव्र दंष्ट्राग्रकोटिपरितष्टविनष्टमूर्तेः नागारिवाहनसुधाप्तिनिवासशौरे लक्ष्मी नृसिंह मम देहि करावलम्बं संसारवृक्षमघबीजमनन्तकर्म शाखायुधं करणभद्रमनङ्कपुष्पम् आरुह्य दुःखपलितं चकितं दयालो लक्ष्मी नृसिंह मम देहि करावलम्बं संसारसागरविशालकरालकाल नग्रगहग्रसितनिग्रहविग्रहस्य व्यघ्रस्य रागनिचयोर्मिनिपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बं संसारसागरनिमज्जनमुह्यमानं दीनं विलोकय विभो करुणानिधे मां प्रह्लादकेतपरिहारपरावतार लक्ष्मी नृसिंह मम देहि करावलम्बं संसारघोरगहने चरतो मुरारे मारोग्रभीकरमृगप्रचुरार्थितस्य आर्तस्य मत्सरनिधाकसुदुःखितस्य लक्ष्मी नृसिंह मम देहि करावलम्बं पत्वा कलेयमपटा बहुतर्जयन्तः कर्षन्ति यत्र पवपाशशतैर्युतं माम् एकाकिनं परवशं चकितं दयालो लक्ष्मी नृसिंह मम देहि करावलम्बं लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम् एकेन चक्रमपरेण करेण शङ्ख मन्येन सिन्धुतनयामवलभ्य तिष्ठन् वामेतरेण वरदाभयपद्मचिह्नं लक्ष्मी नृसिंह मम देहि करावलम्बम् अन्तस्य मे हृदविवेकमहातनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्तकारकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम् प्रह्लादनारदपराशरपुण्डरीक व्यासादिभागवतपुङ्गवहृन्निवास भक्तानुरक्तपरिपालनपारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम् लक्ष्मी नृसिंहचरणाब्जमधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण एतत् पठन्ति मनुजा हरिभक्तियुक्ता ते यान्ति तत्पदसरोजमखण्डरूपम्।